दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। भगवतः जगन्नाथस्य रथयात्रा अद्य प्रभृति प्रारभ्यते। राष्ट्रपति द्रौपदी मुर्मु पुरीनगरे रथयात्रायां सम्मिलिता भवेत्। जुलै मासस्य आधुनिक मॉडर्न मल्टी स्पेशलिटी एस्लिम्स इत्याख्यस्य चिकित्सालयस्य उद्घाटनं कुर्यात्। अमित शाह अद्य प्रातः अहमदाबादस्य श्रीजगन्नाथ मन्दिरे मङ्गलनीराजने सम्मिलितः अभवत्। देशस्य पृथक् पृथक् भागेषु वृष्ट्याधिक्यं जायमानम्। अद्य उत्तरप्रदेशस्य लखनऊ, गोण्डा, गोरखपुरस्थलानि समेत्य 32 जनपदेषु अतिवृष्टेः सञ्चेतना अस्ति प्रख्यापिता। तत्रैव ओडिशा राज्ये पूर्ववर्ति राजस्थाने अपि अतिवृष्टिपातस्य अस्ति सम्भावना। फ्रांस देशे अद्य राष्ट्रपतिपदनिर्वाचनमुद्दिश्य द्वितीयान्तिमचरणाय मतदानम् अनुष्ठितं स्यात्। प्रथमचरणात्मके मतदाने नेशनल रैली इत्येतस्य मरीन ली पेन इत्यनया बहुमतम् अवाप्तम्। प्रथमे चरणे तावत् सर्वाधिकं प्रतिशतं 6% मतदानमासीत् समाचरितम्। विम्बल्डन् इत्येतस्याः प्रतियोगितायाः महिलैकलवर्गे शीर्षवरीयस्त्वं प्राप्तवती इगा श्वान्तेक् इत्येषा यूलिया पुतिनेत्सेवा इत्यनया पराजिता। तत्रैव पुरुषैकलवर्गे नोवाक जोकोविच इत्येषः अर्जितवान् जयम्। अथ स्विट्जरलैंड दलं पराभूय इंग्लैंड दलेन यूरो कप इत्येतस्याः पदकन्दुकप्रतियोगितायाः उपान्त्यचक्रे स्वकं स्थानं सुनिश्चितम्। तत्रैव नीदरलैंड्स दलेन अपि सुनिश्चितम् अन्तिमे चतुर्थक्रमे स्थानम्। साम्प्रतं वार्ताः विस्तृतीकृताः। भगवतः जगन्नाथस्य रथयात्रा अद्य प्रभृति आरभते। अथ जुलै मासस्य 16 दिनाङ्कं यावत् एषा प्रवर्तिष्यते। प्रतिवर्षम् आषाढमासिकस्य शुक्लपक्षस्य द्वितीया तिथितः समारभ्य एषा रथयात्रा दशम्यां तिथौ समाप्ता भवति। ओडिशा राज्यस्य पुरीस्थितात् भगवतः जगन्नाथमन्दिरात् एषा भव्या रथयात्रा समारभते, यत्र प्रभूतसंख्यायां भक्ताः सम्मिलिताः भवन्ति। अत्र भगवन्तं जगन्नाथम् अर्थात् श्रीकृष्णं, तदीयं भ्रातरं बलभद्रम् अथ तदीय भगिनीं सुभद्रां च सुन्दरवस्त्रेषु सुसज्जीकृत्य रथयात्रा एषा प्रदर्शिता भवति। धार्मिकमान्यतानुसारम् एकदा सुभद्रा निजभ्रात्रोः भगवतः श्रीकृष्णस्य बलरामस्य च समक्षं नगरदर्शनार्थं स्वकीयाम् इच्छां प्रकटितवती। एतत् श्रुत्वा भ्रातृद्वयेन निजभगिन्यै सुभद्रायै भव्यरथः सुसज्जीकृतः। अथ तस्मिन् आरुह्य भ्रातृभगिनीत्रयेण नगरस्य भ्रमणं कृतम्। अथ स्वीयमातृभगिन्याः गृहं गुण्डिचा मन्दिरं प्राप्तं। ततः अनन्तरं नगरयात्रां प्रपूर्य भ्रातृभगिन्यः पुनः पुरीनगरं प्रत्यावर्तितवन्तः। ततः प्रभृति एव एषा रथयात्रा प्रतिवर्षं समाचर्यते। ऐषमः जगन्नाथरथयात्रायाम् अद्य राष्ट्रपतिः द्रौपदी मुर्मुः अपि सम्मिलिता भवेत्। केन्द्रीय गृह सहकारिता मंत्री अमित शाह गुजरातस्य प्रवासावधौ अद्य भगवतः जगन्नाथस्य रथयात्रायाः पावने अवसरे अहमदाबादस्य श्रीजगन्नाथमन्दिरे मङ्गलनीराजने सम्मिलितः जातः। गुजरातस्य गांधीनगरे आयोजिते 2021-तमे अन्ताराष्ट्रिय सहकारिता दिवसस्य अवसरे केन्द्रीय सहकारिता मंत्री अमित शाहः जैविकोत्पादानां क्रयणार्थं जनान् समाह्वयत्। तेन कथितं यद् एतेन कृषकाणाम् आयः वर्धितः स्यात् अथ जनाः अपि शुद्ध जैविकोत्पादान् प्राप्नुयुः इति। ऑर्गेनिक फूड का उत्पादन करने वाले किसानों को उचित मूल्य मिल जाए, मुनाफा मिल जाए, इसके लिए आज NCOL के द्वारा भारत ऑर्गेनिक आटा का लोकार्पण हुआ है। मैं अपील करना चाहता हूं, अब 2 ब्रांड हमारे पास,
एक भारत ऑर्गेनिक जो NCOL का है और दूसरा अमूल। ये दोनों विश्वसनीय ब्रांड है। मैं देश भर के लोगों को अपील करना चाहता हूं, आप विश्वास कर ये दोनों ब्रांड खरीदें। ये 100% ऑर्गेनिक है। इसका निर्णय और इसकी पूरी व्यवस्था भारत सरकार ने सुपेरे की। केंद्रीय मंत्री किरण रिजिजू इत्यसौ एक्स इत्याख्ये प्रथिते सामाजिके पटले लिखितवान् यत् भारत प्रशासनस्य संस्तुतिम् आलक्ष्य सम्माननीय राष्ट्रपतिपक्षतः ऐषमः अर्थसङ्कल्पसत्रार्थं जुलै मासस्य 22तमदिनाङ्कतः आगस्ट् मासस्य 12 यावत् संसदः सदनद्वयमेव सर्वथा तत्परं स्यात्। तावदैषमः केन्द्रीयम् अर्थसङ्कल्पपत्रं जुलै मासस्य 23तमे दिनाङ्के लोकसभायां प्रस्तुतं स्यात् इत्यपि सुनिश्चितं स्यात्। प्रधानमंत्री नरेंद्र मोदी श्वः प्रभृति जुलै मासस्य 10 दिनाङ्कं यावत् रशिया ऑस्ट्रिया देशयोः आधिकारिक प्रवासक्रमे रतः स्यात्। प्रधानमंत्री मोदी जुलै मासस्य 8 9 च दिनाङ्कयोः रशिया देशस्य 2 दिनात्मके यात्राक्रमे देशद्वयगते शिखरसम्मेलने भागं गृह्णीयात्। तत्र द्वयोः देशयोः बह्वायामपरस्य सम्बन्धस्य विस्तृतसमीक्षायाः सम्भावना अस्ति। एतस्य अनन्तरं प्रधानमंत्री नरेंद्र मोदी ऑस्ट्रिया देशं प्रति गन्तुं सिद्धः स्यात्। उपराष्ट्रपति जगदीप धनखडः ह्यः प्रभृति केरल राज्यस्य 2 दिवसीये प्रवासे अस्ति। उपराष्ट्रपतिः स्वकीय केरल प्रवासस्य प्रथमे दिने ह्यः भारतीयान्तरिक्ष विज्ञान प्रौद्योगिकी संस्थायाः 12 दीक्षान्तसमारोहे मुख्यातिथिरूपेण भागं गृहीतवान्। उपराष्ट्रपतिना मेधावी छात्रेभ्यः संस्थायाः उत्कृष्टतापदकम् अपि तत्र प्रदत्तं। प्रवासस्य च एतस्य हि द्वितीये दिने अर्थात् अद्य उपराष्ट्रपतिः कोल्लम इत्यस्य अथ अष्टमुदी पृष्ठजलवर्ति क्षेत्रस्य च यात्रायै सन्नद्धः स्यात्। देशस्य अनेक भागेषु एषु दिवसेषु प्रभूता वृष्टिः जायमाना अस्ति। ऋतुविज्ञान विभागेन अद्य उत्तरप्रदेशस्य लखनऊ गोण्डा गोरखपुर नगराणि समेत्य 32 नगरेषु अतिवृष्टेः सञ्चेतना ख्यापिता अस्ति। ओडिशा पूर्ववर्ती राजस्थानयोः अपि अनेकक्षेत्रेषु अधिकवृष्टेः अतिवृष्टिं यावत् इति अनुमानम् अभिव्यक्तमस्ति। अपरत्र दक्षिणवर्तिषु राज्येषु कर्णाटके अपि समा एव नाम अधिकवृष्टेः अतिवृष्टिं यावत् इति अनुमानं विहितमस्ति। अतः पूर्वोत्तरवर्तिषु राज्येषु असम अरुणाचल प्रदेश मेघालयेषु अपि अतिवृष्टेः सम्भावना भारतीय ऋतुविज्ञान विभागेन प्रकटिता अस्ति। उत्तराखण्डस्य मुख्यमंत्री पुष्कर सिंह धामी इत्यसौ ऋतुविज्ञान विभाग पक्षतः निर्गतं राज्यस्य 9 जनपदेषु अधिकवृष्टेः अतिवृष्टिपरं पूर्वानुमानम् आलक्ष्य सम्बद्धान् जनपदाधिकारिणः उच्चसञ्चेतनापरा निर्देशान् ख्यापितवान् अस्ति। ऋतुविज्ञान विभागेन अद्य अल्मोड़ा बागेश्वर चम्पावत नैनीताल पिथौरागढ़ धमसिंह नगर जनपदेषु अधिकवृष्टेः अतिवृष्टिपरम् अनुमानम् अभिव्यक्तमस्ति। नवदिल्लीस्थ केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः लखनऊ परिसरे संस्कृत छात्रान् उद्दिश्य विशिष्टा हि 5 दिवसीया कार्यशाला एका समनुष्ठिता। यत्र केन्द्रीय संस्कृत विश्वविद्यालयस्य पूर्वतः परीक्षिताः तादृशाः रुचिमन्तः छात्राः चिताः ये साश्रयं संस्कृतम् आजीविका क्षेत्रे आधुनिकयुगानुगुणं प्रविध्यादिकं सम्प्रयुज्य आत्मानं संस्कृतं च विशेषतः सर्वसमक्षं पुरस्कुर्युः। येन स्वयमेव साधारणजनाः अपि संस्कृतं विशेषतः स्वरुचिपुरस्सरम् अद्यतनीभूते स्वरूपे अनुभवेयुः इति। तावत् एतदर्थं FTII इत्यतः सम्बद्धाः आधुनिकचलच्चित्रजगतः च सम्पृक्ताः विशिष्टाः मार्गदर्शकाः एतान् संस्कृतछात्रान् विशिष्य 5 दिवसेषु अभिप्रेरितवन्तः। तावत् पश्यन्तु तदीयाभिप्रेरणात् पश्चात् संस्कृतछात्रेण निर्मितां लघ्वीं प्रस्तुतिम् एताम्। नमांसि भूयांसि अद्य वयं स्मः लक्ष्मणपुरस्थे डॉक्टर BR अम्बेडकर इति उद्याने। अत्र वयं द्रष्टुं शक्नुमः किमत्र विद्यते। अत्र ये पाषाणखण्डानि सन्ति तानि सर्वाणि अत्युत्कृष्टानि सन्ति। वयं सर्वे अत्र लोकनायकानां चित्राणि द्रष्टुं शक्नुमः। उक्तमेव भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतस्तथा।
प्रियाः वार्तावलीवीक्षकाः, वार्तावल्याः 150-चतुश्शततमाङ्कस्य पुनः प्रसारणं भवन्तः सर्वे संस्कृतानुरागिणः अद्य प्रातः 7:30 द्रष्टुं शक्नुवन्ति। तावत् पश्यन्तु एतस्य कार्यक्रमविशेषस्य आकर्षणबिन्दून् एतस्मिन् लघुप्रचारचलच्चित्रे। तस्य तद्धारणं वृथा। अष्टादश्यां लोकसभायां तु एतस्मिन् पर्याये संस्कृतभाषया शपथस्वीकर्तारः 22 संख्याकाः सांसदाः सन्ति। अगर मुझे पूर्ण होना है, अगर मुझे भारत की संस्कृति जाननी है, अपने आप को जानना है, तो मुझे संस्कृत अवश्य ही पढ़नी पड़ेगी। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।